अथ अरुणाचलाष्टकम् दर्शनादभ्रसदसि जननात् कमलालये काश्यां तु मरणान्मुक्तिः स्मरणादरुणाचले करुणापूरितापाङ्गं शरणागतवत्सलं तरुणेन्दुजटामौलिं स्मरणादरुणाचलं समस्तजगदाधारं सच्चिदानन्दविग्रहं सहस्ररथसोपेतं स्मरणादरुणाचलं काञ्चनप्रतिमाभासं वाञ्छितार्थफलप्रदं मां च रक्षसुराध्यक्षं स्मरणादरुणाचलं बद्धचन्द्रजटाजूटम् अर्धनारीकलेवरं वर्धमानदयाम्भोधिं स्मरणादरुणाचलं विनायकसुराध्यक्षं विष्णुब्रह्मेन्द्रसेवितं विमलारुणपादाब्जं स्मरणादरुणाचलं मन्दारमल्लिकाजाति कुन्दचम्पकपङ्कजैः इन्द्रादिपूजितां देवीं स्मरणादरुणाचलं सम्पत्करं पार्वतीशं सूर्यचन्द्राग्निलोचनं मन्दस्मितमुखाम्भोजं स्मरणादरुणाचलम् इति श्री अरुणाचलाष्टकम्। न हि शिवस्नेह न तु शिवप्रेम नोऽयं दयावान् करुणाकर न वा प्रार्थयतं शिवं तव सुखाय शिव तु सम्पूर्ण परिपूर्णता हि शिव।